त्वमापो हिष्ठामयभूवसानोर्जेदाधाधनामहिर्णाय दक्षाधयोपस्यपदामोदः शस्य भाजयते हनः औषधेरेव मातरः तस्मा अरङ्गमामपोः यस्य क्षयाय जन्मध आपो जनयधा जनाः। वङ्मानस्तो ग्रेतनायमानायो सीमानो गोभमानो अश्वे घुरीर्गः मानो वीरप्रभाविनो बधिर्हविस्मृन्दासविद्वां हवामहे। भूतमात्रे भरद्वादर्शयः रूपसामानि संशंसि रक्तस्वरकृष्णवर्णानि बीजं गायत्री सावित्री सरस्वती शक्तयः मकार उकार मकार कीलकं मुद्रजे। गोत्रस्य श्रीमान ज्ञानेश्वर नाम मानव को अहम नित्य काम्य कर्म कर्तुम यज्ञोपवीत पवित धारणे विनियोगः। ओम यज्ञोपवीतमोष्टाभ्यां नमः। परम पवित्रं तज्जलिभ्यं स्वाहा। बृहस्पति संप्रस्तात् मध्यमाभ्यां वषट् आयुष्यमग्नं नामिकाभ्यां भो प्रतिमजशुभ्रं कनिष्ठिकाभ्यां भूषण यज्ञोपवीतं तु करतल करपृष्ठाभ्यां। ओम ऋतं च सत्यं परब्रह्म पुरुषं पृष्ठपिङ्गलम् उद्धरेता विरूपक्षं विश्वरूपाय वै नमः। संसंसकर्मदामं।